आद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि आचमनीयं समर्पयामि सर पूछिए सर सखे बौद्धावतारे भारहसत्मासेन अस्यन्मत्वान चान्द्रमाणेन श्री क्रोधीनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ आषाढ़मासे शुक्लपक्षे पंचम्यां शुभतिथौ वासरस्तु सौम्यवासरे शुभनक्षत्रे शुभयोगे शुभकर्णये मंगलविशेषणविशिष्टायां शुभतिथौ श्रीमान् श्रीमतः अस्य यजमानस्य गोत्रः गोत्रोद्भवस्य चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु वासिष्ठमैत्रावणकौण्डिक्षत्रया ऋषयप्रवरान्विता कौण्डिन्यसगोत्रोद्भवस्य रमादेवी नामधेयस्य यजमानसः सहकुटुम्बस्य सपुत्रकस्य वेङ्कटपार्वतीसौ नामधेयस्य रूपादेवी नामधेयस्य शिवानी नामधेयस्य कार्तिक नामधेयस्य यजमानस्य कृष्णप्रसाद नामधेयस्य नागश्रीदेवी नामधेयस्य महती नामधेयस्य रुद्रतेजा नामधेयस्य सहकुटुम्बस्य यजमानस्य कृष्णचैतन्यशर्मनामधेयस्य पूर्णशुभवीक्षणप्रसादसिद्ध्यर्थौ अस्य यजमानस्य गोत्रः गोत्रोद्भवस्य भारद्वाजस्य गोत्रोद्भवस्य सुब्बलक्ष्मी नामधेयस्य नागवेङ्कटसुरेश नामधेयस्य रोहिणी नक्षत्रजातायाः यजमानस्य आदित्यानामधेयस्य मृगशिरा नक्षत्रजातायाः यजमानस्य शीघ्रमे पाणिग्रहणाधिकारयोग्यतासिद्ध्यर्थौ अस्य यजमानस्य गोत्रः गोत्रोत्तरजन्मराशिसम्भाविता येलिनादिशनिसम्पूर्णदोषपरिहारार्थं यजमानस्य धाताधर्मत्तेजमेतस्य निहारिकानामधेयस्य हस्तानक्षत्रजातायाः कन्याराशौ जातस्य यजमानस्य सहपुत्रस्य वैष्णवी नामधेयस्य भरणी नक्षत्रजातायाः मेषराशौ जातस्य यजमानस्य सहकुटुम्बस्य सभाधवस्य श्यामस्थैर्य विजयावयारोग्य गोत्रोद्भवस्य राधाकृष्णनामधेयस्य नागमणि नामधेयस्य दिव्यमेघना नामधेयस्य उमा सत्य वैष्णवी नामधेयस्य चंद्रहास अनंतरायल नामधेयस्य सत्यवती नामधेयस्य सहकुटुम्बस्य सबान्धवस्य श्यामस्थैर्य विजयावयारोग्य ऐश्वर्याभिषिध्यर्थं यजमानस्य मनस्सङ्कल्पित सकलकार्यदिग्विजयाभिषिध्यर्थं यजमानस्य पैडपालगोत्रोद्भवस्य भानुमती नामधेयस्य किरणकुमार नामधेयस्य धातर्मती नामधेयस्य भवानी नामधेयस्य सहकुटुम्बस्य पुत्रिकस्य लक्ष्मी साई धरणी नामधेयस्य निखिला नामधेयस्य तन्विश्राम नामधेयस्य सहकुटुम्बस्य सबान्धवस्य श्यामस्थैर्य विजयावयारोग्य ऐश्वर्याभिषिध्यर्थं यजमानस्य मनस्सङ्कल्पित सकलकार्यदिग्विजयाभिषिध्यर्थं यजमानस्य जनकुलगोत्रोद्भवस्य वेङ्कटेश्वरराव नामधेयस्य वेङ्कटरमणा नामधेयस्य शिवप्रसाद नामधेयस्य वेङ्कटेश्वर नामधेयस्य शिवकुमार नामधेयस्य भाग्यलक्ष्मी नामधेयस्य शिवशंकर नामधेयस्य लक्ष्मीनारायण नामधेयस्य मानसलक्ष्मी नामधेयस्य श्यामलादेवी नामधेयस्य सहकुटुम्बस्य सबान्धवस्य श्यामस्थैर्य विजयारोग्य ऐश्वर्याभिषिध्यर्थम् अस्य यजमानस्य गोत्रः गोत्रोद्भवस्य दासिनोळ गोत्रोद्भवस्य चंद्रशेखर नामधेयस्य मूला नक्षत्रजातायाः यजमानस्य चित्राञ्जनी नामधेयस्य रेवती नक्षत्रजातायाः यजमानस्य दम्पत्योः अन्योन्य दाम्पत्य सुखजीवन प्राप्तिद्वारा सत्सन्तान सौभाग्यदासित्यर्थं शीघ्रमे सुपुत्र प्राप्त्यर्थं परमेश्वरग्रहकटाक्षसिद्ध्यर्थं यजमानस्थैर्य विजयारोग्य ऐश्वर्याभिषिध्यर्थं यजमानस्य दम्पत्योः शीघ्रमे सत्सन्तान सौभाग्यदासित्यर्थं यजमानस्य गौतमसगोत्रोद्भवस्य सुधीर नामधेयस्य प्रणवी नामधेयस्य तन्मयी नामधेयस्य श्रीमयी नामधेयस्य सहकुटुम्बस्य सबान्धवस्य क्षामस्थैर्य विजयारोग्य गणेश नामधेयस्य लक्ष्मी मोनिका नामधेयस्य सहकुटुम्बस्य यजमानस्य दम्पत्योः सत्सन्तान सौभाग्यदासित्यर्थं समस्त आटंक प्रतिबंधक दोष परिहारार्थं शीघ्रमे सुपुत्र प्राप्त्यर्थं यजमानस्य गोत्रः गोत्रोद्भवस्य आनंद